रत्नैकल्पितमासनम् हिमजलैः स्नानम् च दिव्याम्बरम् नानारत्नविभूषितम् मृगमदा मोदाङ्कितम् चन्दनम् जातीचम्पकबिल्वपत्ररचितम् पुष्पम् च धूपम् तथा दीपम् देवदयानिधे पशुपते हृत्कल्पितम् गृह्यता सौवर्णे नवरत्नखण्डरचिते पात्रे घृतम् पायसम् भक्ष्यम् पञ्चविधम् पयोदधियुतम् रम्भाफलम् पानकम् शाखानामयुतम् जलम् रुचिकरम् कर्पूरखण्डोज्ज्वलम् ताम्बूलम् मनसा मया विरचितम् भक्त्या प्रभो स्वीकुरु छत्रम् चामरयोर्युगम् व्यजनकम् च आदर्शकम् निर्मलम् वीणाभेरिमृदङ्गकाहलकला गीतम् च नृत्यम् तथा साष्टाङ्गम् प्रणतिस्तुतिर्बहुविधाः ह्येतत्समस्तम् मया सङ्कल्पेन समर्पितम् तव विभो पूजाम् गृहाण प्रभो आत्मा त्वम् गिरिजामतिः सहचराः प्राणाः शरीरम् गृहम् पूजादे विषयोपभोगरचना निद्रा समाधिस्थितिः सञ्चारः पदयो प्रदक्षिणविधिः स्तोत्राणि सर्वा गिरो यद्यत्कर्म करोमि तत्तदखिलम् शम्भो तवाराधनम् करचरणकृतम् वा कायजं कर्मजं वा श्रवणनयनजं वा मानसं वापराधम् विहितमविहितं वा सर्वमेतत्क्षमस्व जय जय करुणाब्धे श्रीमहादेव शम्भो।